व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। गजाननं भूतगणाधिसेवितं कपीध्यशम्भो फलचारुभक्षणम् उमासुतं शोभविनाशकारकम् नमामि विघ्नेश्वरपादपङ्कजम्। आपदामपहर्तारम् दातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामम् भूयो भूयो नमाम्यहम्। गङ्गाधरमणीयजटा सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा
जननी मध्ये आता मैया जननी मध्ये आता शरण पडे जो देवी शरण पडे जो देवी जो करे हे